न कञ्चन वसतौ प्रत्याचक्षेत तद्व्रतम्। तस्माद्यया कया च विधया बह्वन्नम् प्राप्नुयात्। अराध्यस्मा अन्नमित्याचक्षते। एतद्वै मुखतोऽन्नगम् राद्धम्। मुखतोऽस्मा अन्नगम् राध्यते। एतद्वै मध्यतोऽन्नगम् राद्धम्। मध्यतोऽस्मा अन्नगम् राध्यते। एतद्वा अन्ततोऽन्नगम् राद्धम्। अन्ततोऽस्मा अन्नगम् राध्यते। य एवं वेद क्षेम इति वाचि।